श्री सूर्य दिव्य कवच स्तोत्रम पितृदोष शांति सर्वरोगनाश पद प्रतिष्ठा हेतु। ओम श्री गणेशाय नमः। सरस्वमुनि शार्दूल सूर्यस्य कवचं शुभां शरीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं देदीप्यमानं मुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रकिरणं स्तोत्रमेतदुदीरयेत्। शिरो मे भास्करः पातु ललाटे अमितद्युतिः नेत्रे दिनमणिः पातु सरोवरे वासवेश्वरः घ्राणं धर्मघ्रणिः पातु वदनं वेदवाहनः जिह्वा मे मानदो पातु कण्ठे मे सुरवन्दितः स्कन्धौ प्रभाकरं पातु वक्षः पातु जनप्रियः पातु पातौ द्वादशात्मा सर्वाङ्गं सकलेश्वरः सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भुर्जपत्रके दधाति यः करे तस्य वसगाः सर्वसिद्धयः। सुस्नातो यो जपेत् सम्यक् योधीते स्वस्थमानसः स रोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति। सरस्वमुनि शार्दूल सूर्यस्य कवचं शुभां शरीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं देदीप्यमानं मुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रकिरणं स्तोत्रमेतदुदीरयेत्। शिरो मे भास्करः पातु ललाटे अमितद्युतिः नेत्रे दिनमणिः पातु सरोवरे वासवेश्वरः घ्राणं धर्मघ्रणिः पातु वदनं वेदवाहनः जिह्वा मे मानदो पातु कण्ठे मे सुरवन्दितः स्कन्धौ प्रभाकरं पातु वक्षः पातु जनप्रियः पातु पातौ द्वादशात्मा सर्वाङ्गं सकलेश्वरः सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भुर्जपत्रके दधाति यः करे तस्य वसगाः सर्वसिद्धयः। सुस्नातो यो जपेत् सम्यक् योधीते स्वस्थमानसः स रोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति। सरस्वमुनि शार्दूल सूर्यस्य कवचं शुभां शरीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं देदीप्यमानं मुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रकिरणं स्तोत्रमेतदुदीरयेत्। शिरो मे भास्करः पातु ललाटे अमितद्युतिः नेत्रे दिनमणिः पातु सरोवरे वासवेश्वरः घ्राणं धर्मघ्रणिः पातु वदनं वेदवाहनः जिह्वा मे मानदो पातु कण्ठे मे सुरवन्दितः स्कन्धौ प्रभाकरं पातु वक्षः पातु जनप्रियः पातु पातौ द्वादशात्मा सर्वाङ्गं सकलेश्वरः सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भुर्जपत्रके दधाति यः करे तस्य वसगाः सर्वसिद्धयः। सुस्नातो यो जपेत् सम्यक् योधीते स्वस्थमानसः
स लोकमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति सरस्वमुनिशार्दूलसूर्यस्य कवचं शुभां शरीरारोग्यदं दिव्यं सर्वसौभाग्यदायकां देदीप्यमानं मुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रकिरणं स्तोत्रमेतदुदीरयेत् शिरो मे भास्करः पातु ललाटे अमितद्युतिः नेत्रे दिनमणिः पातु सर्वमे वासवेश्वरः घ्राणं धर्मघ्निः पातु वदनं वेदवाहनः जिह्वा मे मानदो पातु कण्ठे मे सुरवन्दितः स्कन्धौ प्रभाकरं पातु वक्षः पातु जनप्रियः पातु पादौ द्वादशात्मा सर्वाङ्गं सकलेश्वरः सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भुजपत्रके दधाति यः करे तस्य वसगाः सर्वसिद्धयः सुस्नातो यो जपेत् सम्यक् योधीते स्वस्थमानसः स रोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति सरस्वमुनिशार्दूलसूर्यस्य कवचं शुभां शरीरारोग्यदं दिव्यं सर्वसौभाग्यदायकां देदीप्यमानं मुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रकिरणं स्तोत्रमेतदुदीरयेत् शिरो मे भास्करः पातु ललाटे अमितद्युतिः नेत्रे दिनमणिः पातु सर्वमे वासवेश्वरः घ्राणं धर्मघ्निः पातु वदनं वेदवाहनः जिह्वा मे मानदो पातु कण्ठे मे सुरवन्दितः स्कन्धौ प्रभाकरं पातु वक्षः पातु जनप्रियः पातु पादौ द्वादशात्मा सर्वाङ्गं सकलेश्वरः सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भुजपत्रके दधाति यः करे तस्य वसगाः सर्वसिद्धयः सुस्नातो यो जपेत् सम्यक् योधीते स्वस्थमानसः स रोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति सरस्वमुनिशार्दूलसूर्यस्य कवचं शुभां शरीरारोग्यदं दिव्यं सर्वसौभाग्यदायकां देदीप्यमानं मुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रकिरणं स्तोत्रमेतदुदीरयेत् शिरो मे भास्करः पातु ललाटे अमितद्युतिः नेत्रे दिनमणिः पातु सर्वमे वासवेश्वरः घ्राणं धर्मघ्निः पातु वदनं वेदवाहनः जिह्वा मे मानदो पातु कण्ठे मे सुरवन्दितः स्कन्धौ प्रभाकरं पातु वक्षः पातु जनप्रियः पातु पादौ द्वादशात्मा सर्वाङ्गं सकलेश्वरः सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भुजपत्रके दधाति यः करे तस्य वसगाः सर्वसिद्धयः सुस्नातो यो जपेत् सम्यक् योधीते स्वस्थमानसः स रोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति
सरस्वमुनिशार्दूलसूर्यस्य कवचं शुभां सविवारोग्यदं दिव्यं सर्वसौभाग्यदायकां देदीप्यमानं मुकुटं स्फुवनमकरकुण्डलं ध्यात्वा सहस्रकिरणं स्तोत्रमेतदुदीरयेत्। शिरो मे भास्करः पातु ललाटे अमितद्युतिः नेत्रे दिनमणिः पातु सर्वमे वासवेश्वरः घ्राणं धर्मघ्निः पातु वदनं वेदवाहनः जिह्वा मे मानदो पातु कण्ठे मे सुरवन्दितः स्कन्धौ प्रभाकरं पातु वक्षः पातु जनप्रियः पातु पादौ द्वादशात्मा सर्वाङ्गं सकलेश्वरः सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भुजपत्रके दधाति यः करे तस्य वसगाः सर्वसिद्धयः। सुस्नातो यो जपेत् सम्यक् योधीते स्वस्थमानसः स रोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति। सरस्वमुनिशार्दूलसूर्यस्य कवचं शुभां सविवारोग्यदं दिव्यं सर्वसौभाग्यदायकां देदीप्यमानं मुकुटं स्फुवनमकरकुण्डलं ध्यात्वा सहस्रकिरणं स्तोत्रमेतदुदीरयेत्। शिरो मे भास्करः पातु ललाटे अमितद्युतिः नेत्रे दिनमणिः पातु सर्वमे वासवेश्वरः घ्राणं धर्मघ्निः पातु वदनं वेदवाहनः जिह्वा मे मानदो पातु कण्ठे मे सुरवन्दितः स्कन्धौ प्रभाकरं पातु वक्षः पातु जनप्रियः पातु पादौ द्वादशात्मा सर्वाङ्गं सकलेश्वरः सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भुजपत्रके दधाति यः करे तस्य वसगाः सर्वसिद्धयः। सुस्नातो यो जपेत् सम्यक् योधीते स्वस्थमानसः स रोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति। सरस्वमुनिशार्दूलसूर्यस्य कवचं शुभां सविवारोग्यदं दिव्यं सर्वसौभाग्यदायकां देदीप्यमानं मुकुटं स्फुवनमकरकुण्डलं ध्यात्वा सहस्रकिरणं स्तोत्रमेतदुदीरयेत्। शिरो मे भास्करः पातु ललाटे अमितद्युतिः नेत्रे दिनमणिः पातु सर्वमे वासवेश्वरः घ्राणं धर्मघ्निः पातु वदनं वेदवाहनः जिह्वा मे मानदो पातु कण्ठे मे सुरवन्दितः स्कन्धौ प्रभाकरं पातु वक्षः पातु जनप्रियः पातु पादौ द्वादशात्मा सर्वाङ्गं सकलेश्वरः सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भुजपत्रके दधाति यः करे तस्य वसगाः सर्वसिद्धयः। सुस्नातो यो जपेत् सम्यक् योधीते स्वस्थमानसः स रोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति। सरस्वमुनिशार्दूलसूर्यस्य कवचं शुभां
सविवारोग्यदं दिव्यं सर्वसौभाग्यदायकं देदीप्यमानं मुकुटं स्फुवनमकरकुण्डलं ध्यात्वा सहस्रकिरणं स्तोत्रमेतदुदीरयेत्। शिरो मे भास्करः पातु ललाटे अमितद्युतिः नेत्रे दिनमणिः पातु सर्वमे वासवेश्वरः घ्राणं धर्मघ्रणिः पातु वदनं वेदवाहनः जिह्वा मे मानदो पातु कण्ठे मे सुरवन्दितः स्कन्धौ प्रभाकरं पातु वक्षः पातु जनप्रियः पातु पादौ द्वादशात्मा सर्वाङ्गं सकलेश्वरः सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भुजपत्रके दधाति यः करे तस्य वसगाः सर्वसिद्धयः सुस्नातो यो जपेत सम्यक् योधीते स्वस्थमानसः स रोगमुक्तो दीर्घायु सुखं पुष्टिं च विन्दति। सूर्यस्य कवचं शुभां सविवारोग्यदं दिव्यं सर्वसौभाग्यदायकं देदीप्यमानं मुकुटं स्फुवनमकरकुण्डलं ध्यात्वा सहस्रकिरणं स्तोत्रमेतदुदीरयेत्। शिरो मे भास्करः पातु ललाटे अमितद्युतिः नेत्रे दिनमणिः पातु सर्वमे वासवेश्वरः घ्राणं धर्मघ्रणिः पातु वदनं वेदवाहनः जिह्वा मे मानदो पातु कण्ठे मे सुरवन्दितः स्कन्धौ प्रभाकरं पातु वक्षः पातु जनप्रियः पातु पादौ द्वादशात्मा सर्वाङ्गं सकलेश्वरः सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भुजपत्रके दधाति यः करे तस्य वसगाः सर्वसिद्धयः सुस्नातो यो जपेत सम्यक् योधीते स्वस्थमानसः स रोगमुक्तो दीर्घायु सुखं पुष्टिं च विन्दति। सरस्वमुनिशार्दूल सूर्यस्य कवचं शुभां सविवारोग्यदं दिव्यं सर्वसौभाग्यदायकं देदीप्यमानं मुकुटं स्फुवनमकरकुण्डलं ध्यात्वा सहस्रकिरणं स्तोत्रमेतदुदीरयेत्। शिरो मे भास्करः पातु ललाटे अमितद्युतिः नेत्रे दिनमणिः पातु सर्वमे वासवेश्वरः घ्राणं धर्मघ्रणिः पातु वदनं वेदवाहनः जिह्वा मे मानदो पातु कण्ठे मे सुरवन्दितः स्कन्धौ प्रभाकरं पातु वक्षः पातु जनप्रियः पातु पादौ द्वादशात्मा सर्वाङ्गं सकलेश्वरः सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भुजपत्रके दधाति यः करे तस्य वसगाः सर्वसिद्धयः सुस्नातो यो जपेत सम्यक् योधीते स्वस्थमानसः स रोगमुक्तो दीर्घायु सुखं पुष्टिं च विन्दति। सरस्वमुनिशार्दूल सूर्यस्य कवचं शुभां सविवारोग्यदं दिव्यं सर्वसौभाग्यदायकं
देदीप्यमानं मुकुटं स्फुवन्मकरकुण्डलं ध्यात्वा सहस्रकिरणं स्तोत्रमेतदुदीरयेत्। शिरो मे भास्करः पातु ललाटे अमितद्युतिः नेत्रे दिनमणिः पातु सर्वमे वासवेश्वरः घ्राणं धर्मघ्रणिः पातु वदनं वेदवाहनः जिह्वा मे मानदो पातु कण्ठे मे सुरवन्दितः स्कन्धौ प्रभाकरं पातु वक्षः पातु जनप्रियः पातु पादौ द्वादशात्मा सर्वाङ्गं सकलेश्वरः सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भुजपत्रके दधाति यः करे तस्य वसगाः सर्वसिद्धयः सुस्नातो यो जपेत् सम्यक् योधीते स्वस्थमानसः स रोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति। सरस्वमुनिशार्दूलसूर्यस्य कवचं शुभां शरीरारोग्यदं दिव्यं सर्वसौभाग्यदायकां देदीप्यमानं मुकुटं स्फुवन्मकरकुण्डलं ध्यात्वा सहस्रकिरणं स्तोत्रमेतदुदीरयेत्। शिरो मे भास्करः पातु ललाटे अमितद्युतिः नेत्रे दिनमणिः पातु सर्वमे वासवेश्वरः घ्राणं धर्मघ्रणिः पातु वदनं वेदवाहनः जिह्वा मे मानदो पातु कण्ठे मे सुरवन्दितः स्कन्धौ प्रभाकरं पातु वक्षः पातु जनप्रियः पातु पादौ द्वादशात्मा सर्वाङ्गं सकलेश्वरः सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भुजपत्रके दधाति यः करे तस्य वसगाः सर्वसिद्धयः सुस्नातो यो जपेत् सम्यक् योधीते स्वस्थमानसः स रोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति। सरस्वमुनिशार्दूलसूर्यस्य कवचं शुभां शरीरारोग्यदं दिव्यं सर्वसौभाग्यदायकां देदीप्यमानं मुकुटं स्फुवन्मकरकुण्डलं ध्यात्वा सहस्रकिरणं स्तोत्रमेतदुदीरयेत्। शिरो मे भास्करः पातु ललाटे अमितद्युतिः नेत्रे दिनमणिः पातु सर्वमे वासवेश्वरः घ्राणं धर्मघ्रणिः पातु वदनं वेदवाहनः जिह्वा मे मानदो पातु कण्ठे मे सुरवन्दितः स्कन्धौ प्रभाकरं पातु वक्षः पातु जनप्रियः पातु पादौ द्वादशात्मा सर्वाङ्गं सकलेश्वरः सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भुजपत्रके दधाति यः करे तस्य वसगाः सर्वसिद्धयः सुस्नातो यो जपेत् सम्यक् योधीते स्वस्थमानसः स रोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति। सरस्वमुनिशार्दूलसूर्यस्य कवचं शुभां शरीरारोग्यदं दिव्यं सर्वसौभाग्यदायकां देदीप्यमानं मुकुटं स्फुवन्मकरकुण्डलं
ध्यात्वा सहस्रकिरणं स्तोत्रमेतदुदीरयेत् शिरो मे भास्करः पातु ललाटे अमितद्युतिः नेत्रे दिनमणिः पातु सर्वमे वासवेश्वरः घ्राणं धर्मघ्रणिः पातु वदनं वेदवाहनः जिह्वा मे मानदो पातु कण्ठे मे सुरवन्दितः स्कन्धौ प्रभाकरं पातु वक्षः पातु जनप्रियः पातु पादौ द्वादशात्मा सर्वाङ्गं सकलेश्वरः सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भुजपत्रके दधाति यः करे तस्य वसगाः सर्वसिद्धयः सुस्नातो यो जपेत् सम्यक् योधीते स्वस्थमानसः स रोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति सरस्वमुनिशार्दूलसूर्यस्य कवचं शुभां शरीरारोग्यदं दिव्यं सर्वसौभाग्यदायकां देदीप्यमानं मुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रकिरणं स्तोत्रमेतदुदीरयेत् शिरो मे भास्करः पातु ललाटे अमितद्युतिः नेत्रे दिनमणिः पातु सर्वमे वासवेश्वरः घ्राणं धर्मघ्रणिः पातु वदनं वेदवाहनः जिह्वा मे मानदो पातु कण्ठे मे सुरवन्दितः स्कन्धौ प्रभाकरं पातु वक्षः पातु जनप्रियः पातु पादौ द्वादशात्मा सर्वाङ्गं सकलेश्वरः सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भुजपत्रके दधाति यः करे तस्य वसगाः सर्वसिद्धयः सुस्नातो यो जपेत् सम्यक् योधीते स्वस्थमानसः स रोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति सरस्वमुनिशार्दूलसूर्यस्य कवचं शुभां शरीरारोग्यदं दिव्यं सर्वसौभाग्यदायकां देदीप्यमानं मुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रकिरणं स्तोत्रमेतदुदीरयेत् शिरो मे भास्करः पातु ललाटे अमितद्युतिः नेत्रे दिनमणिः पातु सर्वमे वासवेश्वरः घ्राणं धर्मघ्रणिः पातु वदनं वेदवाहनः जिह्वा मे मानदो पातु कण्ठे मे सुरवन्दितः स्कन्धौ प्रभाकरं पातु वक्षः पातु जनप्रियः पातु पादौ द्वादशात्मा सर्वाङ्गं सकलेश्वरः सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भुजपत्रके दधाति यः करे तस्य वसगाः सर्वसिद्धयः सुस्नातो यो जपेत् सम्यक् योधीते स्वस्थमानसः स रोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति सरस्वमुनिशार्दूलसूर्यस्य कवचं शुभां शरीरारोग्यदं दिव्यं सर्वसौभाग्यदायकां देदीप्यमानं मुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रकिरणं स्तोत्रमेतदुदीरयेत्
शिवो मे भास्करः पातु ललाटे अमितद्युतिः नेत्रे दिनमणिः पातु सर्वमेवासवेश्वरः घ्राणं धर्मध्वनिः पातु वदनं वेदवाहनः जिह्वा मे मानदो पातु कण्ठे मे सुरवन्दितः स्कन्धौ प्रभाकरं पातु वक्षः पातु जनप्रियः पातु पातौ द्वादशात्मा सर्वाङ्गं सकलेश्वरः सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भुर्जपत्रके दधाति यः करे तस्य वसगाः सर्वसिद्धयः सुस्नातो यो जपेत् सम्यक् योधीते स्वस्थमानसः स रोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति सरस्वमुनिशार्दूलसूर्यस्य कवचं शुभां शरीरारोग्यदं दिव्यं सर्वसौभाग्यदायकां देदीप्यमानं मुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रकिरणं स्तोत्रमेतदुदीरयेत् शिवो मे भास्करः पातु ललाटे अमितद्युतिः नेत्रे दिनमणिः पातु सर्वमेवासवेश्वरः घ्राणं धर्मध्वनिः पातु वदनं वेदवाहनः जिह्वा मे मानदो पातु कण्ठे मे सुरवन्दितः स्कन्धौ प्रभाकरं पातु वक्षः पातु जनप्रियः पातु पातौ द्वादशात्मा सर्वाङ्गं सकलेश्वरः सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भुर्जपत्रके दधाति यः करे तस्य वसगाः सर्वसिद्धयः सुस्नातो यो जपेत् सम्यक् योधीते स्वस्थमानसः स रोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति।